कति काकाः? रामः तेनालीग्रामतः आगतः, अतः सः तेनालीरामः इति प्रसिद्धः। विजयनगरसाम्राज्यस्य सम्राट् कृष्णदेवरायः, तस्य आस्थाने तेनालीरामः विदूषकः। सः महाराजस्य आप्तमित्रम् अपि। रामः चतुरः। एकदा महाराजः रामस्य चातुर्यं परीक्षितुम् इच्छति। महाराजः वदति, राम, वदतु, अस्माकं राज्ये कति काकाः सन्ति इति। रामः वदति, महाराज, एतस्य उत्तरं तु सरलमस्ति। अद्य शनिवासरः, आगामिनि शनिवासरे अहं काकान् गणयित्वा उत्तरं वदामि। महाराजः ज्ञापयति, प्रश्नस्य उत्तरे दोषः अस्ति चेत् शिरश्छेदः एव दण्डः। रामः चिन्ताक्रान्तः चिन्तयति, शनिवासरः शीघ्रमेव आगच्छति, कथं काकान् गणयामि इति न जानामि। सप्ताहः एवमेव गच्छति। महाराजः चिन्तयति, श्वः रामः सभामागच्छति, कति काकाः सन्ति इति न जानामि इति एव वदति। प्राणभिक्षां याचति, मनसि मन्दं हसति। शनिवासरे प्रातःकाले रामः राजसभाम् आगच्छति। महाराजः पृच्छति, भोः, मम प्रश्नस्य उत्तरं ज्ञातवान् किम्? रामः मन्दहासेन वदति, हे राजन्, अतीव कष्टेन अहं सर्वेषां काकानां गणनां कृतवान्। अस्माकं राज्ये 1,06,523 काकाः सन्ति। कृष्णदेवरायः आश्चर्यान्वितः। सः वदति, मम भटाः पुनः गणयन्ति। काकाः न्यूनाः चेत् भवान् शिरश्छेदार्थं सिद्धः अस्ति किम्? रामः हसन् उत्तरति, शिरश्छेदः किमर्थं राजन्? न्यूनाः चेत् केचन काकाः बान्धवान् द्रष्टुं प्रवासे गतवन्तः इति चिन्तयतु। महाराजः किञ्चित् क्रोधेन वदति, अस्तु अस्तु, काकाः अधिकाः चेत् भवतः शिरश्छेदः भविष्यति, सिद्धः भवतु। रामः पुनः हसन् विनम्रतया वदति, राजन्, भटाः अधिकान् काकान् पश्यन्ति चेत् अन्यराज्यतः बान्धवाः अस्माकं काकान् द्रष्टुम् आगतवन्तः इति चिन्तयतु। महाराजः क्रोधं त्यजति, रामस्य चातुर्यं दृष्ट्वा सन्तुष्टः भवति। पारितोषिकानि दत्त्वा सम्मानं करोति। नीतिः: अनायासेन समाधानं बुद्ध्या शक्यते। Thousands of free Sanskritam stories in Sarala Sanskritam as picture videos, comic books, audiobooks and storybooks. Visit gurukula.com.